तमेव तमेव चार्च चार्च यन्नित्यं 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 तमेव चार्चयन्नित्यं तमेव चार्चयन्नित्यं भक्त्या भक्त्या पुरुषमव्ययं मव्ययं पुरुषमव्ययं भक्त्या पुरुषमव्ययं तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् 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 स्तुवन् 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 ध्यायन् स्तुवन् ध्यायन् स्तुवन् नमस्यं च नमस्यं च नमस्यं च ध्यायन् स्तुवन् नमस्यं च ध्यायन् स्तुवन् नमस्यं च यजमान यजमानस्तमेव च तमेव च यजमानस्तमेव च यजमानस्तमेव च तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यं च यजमानस्तमेव च तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यं च यजमानस्तमेव च